गणेशाय नमः अस्य श्री राम रक्षा स्तोत्र मंत्रस्य बुद्धपौषिक ऋषि श्री सीता राम चंद्र देवता अनुष्टुप चंद्रः सीता शक्ति श्रीमद् हनुमान कीलकम् श्री राम चंद्र प्रीत्यार्थे जपे विनियोगः असद्यानं ध्यायेदाजानुवाम् दुःशरदर्शम् बद्ध बद्मा र्धिनेत्रं प्रसन्नं वामङ्कारु ललितामुखकमलविलोचनं नीलधावं नानालङ्कारदीपतं ददधुरीलमण्डलं रामचन्द्रं सिद्धानं चरितं रघुनाथस्य शतकोटिप्रविष्टरम् एकैकवक्षरं भुंसामहावातकराशनं द्यादानी लघ्वनश्यामं रामं राधैवलोचनं द्यादानी लघुवनश्यामं रामं राधैवलोचनम्